श्रद्धेयाः मम प्रियाः छात्राः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठेन आयोजितायाम् अस्याम् ई पाठशालायां भवतां समेषां सुस्वागतम्। रसगंगाधरस्य आलोचना अस्माभिः विधीयते। इतः पूर्वम् अस्माभिः रसविषये आलोचना कृता अस्ति। अधुना पुनः अयं विचारः अग्रे प्रचलिष्यति। तत्र अस्माकम् अधुना यः पाठ्यांशः आलोचयिष्यते तत्र वक्ष्यमाणरूपेण पाठ्यविभागाः अस्माभिः परिकल्पिताः सन्ति। ते पाठ्यांशाः एवं रूपेण भवन्ति। सावधानतया शृण्वन्तु भवन्तः तान् पाठ्यांशान्। ते च पाठ्यांशाः इत्थमेव सन्ति यथा रसविरोधः, रसदोषानाम् आलोचना, रसविरोध परिहारः, अनौचित्यस्य आलोचना, प्रकृति आलोचना, गीतगोविन्दकारस्य जयदेवस्य खण्डनं, कुत्रचित् अनौचित्यङपि दोषरूपेण न परिगण्यते। यद्यपि अनौचित्यं तु रसभङ्गस्य मुख्यं कारणमिति आचार्य आनन्दवर्धनेन प्रतिपादितं, तथापि सर्वदा सर्वत्र च इदम् अनौचित्यं दोषरूपेण न परिगण्यते। कुत्रचित् अनौचित्यस्य अपि उपकारकत्वं वर्तते। अस्मिन् विषये अस्माभिः आलोचयिष्यते। तर्हि अधुना मया एते जे पाठ्यविभागाः अत्र भवतां पुरस्तात् प्रस्तुताः, क्रमशः वयं तान् पाठ्यांशान् आलोचयामः। इतः पूर्वम् अस्माभिः रसविषये आलोचना कृता। तत्र जे नवरसाः सन्ति तेषां विषये अपि तत्र बहु विस्तरशः आलोचना कृता अस्ति जगन्नाथेन। तत्र संक्षेपरूपेण अस्माभिः मुख्याः बिन्दवः आलोच्यन्ते। अस्मिन् प्रसंगे रसः यः काव्यस्य आत्मरूपेण रसवादिभिः आचार्यैः स्वीकृतः अस्ति, तस्य रसस्य कथं विरोधो जायते, तस्य विरोधस्य अपि परिहारः कथमस्ति, तत्र रसस्य उपोद्बलने वर्धने प्रकृत्यादीनां विनियोजनं कथमस्ति, तत्रापि औचित्यपूर्वकं कथं समेषां व्यवहारः भवेत् इति एवं रूपेण आचार्यः जगन्नाथः अस्माकं सविधे रसगंगाधरस्य अस्मिन् पाठ्यभागे आलोचयति। ताम् आलोचनां वयं पुनः आलोचयामः। यतः मूले यत्किञ्चित् वर्तते तस्य आलोचनेन अस्माकं बुद्धिः विकसिता भवेत्। एतदर्थं मया अत्र केचन उपपाठाः स्थिरीकृताः सन्ति। अधुना तेषाम् उपपाठानां क्रमशः आलोचना अस्माभिः क्रियते। कृपया भवन्तः शृण्वन्तु। तत्र रसगंगाधरस्य रसविरोध प्रसंगः यदा आगच्छति तदानीं पंडितराजः जगन्नाथः लिखति, एतेषां परस्परं कैरपि सह अविरोधः कैरपि विरोधः इति प्रसंगे पंडितराजः कथयति। तत्र वीरशृङ्गारयोः मध्ये, शृङ्गारहास्ययोः मध्ये, वीर अद्भुतयोः मध्ये, वीररौद्रयोः मध्ये, शृङ्गार अद्भुतयोः मध्ये अविरोधः वर्तते। तर्हि कुत्र विरोधः अस्ति अस्मिन् प्रसंगे सः तत्र पुनः लिखति। शृङ्गार विभत्सयोः, शृङ्गार करुणयोः, वीर भयानकयोः, शांत रौद्रयोः, शांत शृङ्गारयोश्च विरोधः। अत्र अस्माकं मनसि शङ्का आगच्छति, रसः भवति परं ब्रह्म सदृशः, ब्रह्मास्वाद सहोदरः रसः इति उच्यते। तर्हि रसविरोधः कथमस्ति? किम् एकस्य ब्रह्मणः अपरेण ब्रह्मणा सह विरोधो जायते वा? तर्हि रसविरोधः कथं? यदि रसः ब्रह्मस्वरूपः अस्ति तर्हि ब्रह्मस्वरूपस्य रसस्य अपरेण ब्रह्मस्वरूपेण रसेन सह कथं विरोधः आपतति? एतस्य परिष्करणे अपि आचार्यैः उक्तमस्ति। अत्र रसविरोधः इति कथनेन स्थायीभावस्य ग्रहणं क्रियताम्। रसविरोधः इति उक्ते उपाधिरूपेण यः स्थायीभावः अस्ति, स्थायीभावेन सह स्थायीभावस्य विरोधः इति कल्पनीयम्। अतः रसविरोधः इति कथनेन न ब्रह्मस्वरूपस्य रसस्य ब्रह्मस्वरूपेण अपरेण रसेन सह विरोधः, प्रत्युत उपाधिरूपेण विद्यमानस्य
स्थायी भावस्य अपरेण स्थायी भावेन सह विरोधः इति मंतव्यम्। तत्र कविना प्रकृतरसं परिपुष्टुकामेन तदभिव्यञ्जके काव्ये तद्विरुद्धरसाङ्गानां निबन्धनं न कार्यं तथा हि सति तदभिव्यक्तौ विरुद्धः प्रकृतं बाधेत सुन्दोपसुन्दन्यायेन उभयोः उपहतिः वा स्यात्। सुन्दोपसुन्दन्यायः इति वर्तते रामायणे। सुन्दः इति कश्चित् राक्षसः, उपसुन्दः इति तस्य भ्राता। तत्र कामपि स्वर्गीयां तरुणीं लब्धुम् उभयोः मध्ये कलहो जातः। तेन कलहेन उभयोः मृत्युरपि जातः। एतेन किं ज्ञायते? सुन्दः यथा बलवान् तस्य भ्राता उपसुन्दोऽपि तथा बलवान् आसीत्। समानयोः बलवतोः तयोः मध्ये यदा कलहः जातः तदानीं कश्चित् एकः अपरस्य उपरि विजेता न जातः। अतः अन्ततो गत्वा उभयोः मृत्युः जातः। तद्वत् यदि रसविरोधः काव्ये स्यात् तर्हि प्रकृतरसस्य प्रकाशनं न भवेत्। प्रत्युत प्रकृतरसेन सह विरोधिनः रसस्य अपि विनाशः भवेत्। रसस्य विनाशः इत्युक्ते उभयोः आस्वादनं कर्तुं न शक्यते। यदि विरुद्धरसस्य परिहारः क्रियेत तर्हि प्रकृतरसस्य प्रकाशने कापि बाधा न स्यात्। प्रकृतरसस्य आस्वादनं सम्यक् रूपेण सहृदैः कर्तुं शक्येत। अतएव रसस्य आस्वादने कापि बाधापि न जायेत। तत्र काव्यस्य मूल्यमपि वर्धिष्यते। अस्मिन् प्रसंगे जगन्नाथः कथयति यदि विरुद्धयोः रसयोः एकत्र समावेशः क्रियते तर्हि विरोधं परिहृत्य एव तयोः रसयोः सन्निवेशः करणीयः। तथा हि विरोधस्तावत् द्विविधः भवति। एकः स्थितिविरोधः, ज्ञानविरोधश्च अपरः। यदा तदधिकरणावृत्तितारूपः भवति तदा आद्यः स्थितिविरोधः भवति। यदा तद् ज्ञानप्रतिबद्ध ज्ञानकल्पनत्वं भवति तदा द्वितीयः रसविरोधः जायते। यदि अधिकरणान्तरे विरोधिनः स्थापनं क्रियेत तर्हि प्रथमः स्थितिविरोधः दोषः निवर्तते। यथा नायकगतत्वेन वीररसे प्रतिनायके भयानकरसस्य वर्णनम्। एवं चेत् तर्हि वीरभयानकयोः मध्ये यः विरोधः अस्ति तस्य विरोधस्य परिहारः स्यात्। नायके वीररसस्य परिकल्पना, प्रतिनायके भयानकरसस्य परिकल्पना यदि स्यात् तर्हि उभयोः मध्ये विरोधः परिहृतः स्यात्। पृथक् स्थितिकरणेन अत्र विरोधस्य परिहारः जायते। तत्र एतस्य उदाहरणं दर्शयितुं जगन्नाथः स्वरचितम् एकं पद्यमपि अत्र उपस्थापयति। कुण्डलीकृतकोदण्ड दोर्दण्डस्य पुरस्तव मृगारतरिव मृगाः परे नैवावत स्थिरे। चाटुकारस्य इदं वचनं। चाटुकारः कथयति यदा भवान् कुण्डलाकारेण धनुषः आकर्षणं कृतवान् तदानीं ये शत्रवः आसन् ते पलायिताः। यथा सिंहस्य पुरस्तात् मृगाः स्थातुमर्हन्ति तथा भवतः पुरस्तात् एते अपि शत्रवः स्थातुम् अशक्ताः जाताः। अत्र नायके वीररसस्य स्थापना कृता अस्ति। भयानकरसः प्रतिनायकभूतेषु शत्रुषु कृता अस्ति। अतः भयानकरसस्य स्थापना प्रतिनायके वर्तते। अतः अत्र रसस्य यः विरोधः आसीत् सः विरोधः परिहृतः जातः। रसान्तरस्य विरोधिनः सन्धिकर्तुः इव अन्तराळे अवस्थापने द्वितीयोऽपि निवर्तते। यथा जगन्नाथः कथयति स्वरचितायाम् आख्यायिकायां कण्वाश्रमगतस्य श्वेतकेतोः महर्षेः सान्तरस प्रधाने वर्णने प्रस्तुते किमिदमनाकलितपूर्वं रूपं कोऽयं अनिर्वाच्यः वचन रचनायाः मधुरिमा इति अद्भुत रसस्य अवस्थापनेन वरवर्णिनी प्रति अनुरागः वर्णितः अस्ति। अत्र कथनस्य इदं तात्पर्यं यद्यपि शान्तशृङ्गारयोः मध्ये विरोधः वर्तते, एकत्र शृङ्गाररसः अन्यत्र शान्तरसः, मध्ये तु अपरः कश्चित् उदासीनः रसः अत्र आगच्छति। अतः उभयोः मध्ये विरोधः
परिहृतः भवति। स चौदासीनः रसः भवति अद्भुतरसः कोऽयं वचनमधुरिमा इति कथनेन अत्र अद्भुतरसस्य उपस्थितिर्जायते। अतः शान्तशृङ्गारयोर्मध्ये विरोधः अपहृतो जातः। अन्यतपि उदाहरणं प्रदर्शितुं सः लिखति सुराङ्गनाभिराश्लिष्टाः व्यम्नीभिरभिमानगाः विलोकन्ते निजान् देहान् फेरु नारिभिरावृतान्। अत्र सुराङ्गना मृतशरीरयोः आलम्बनयोः शृङ्गारविभत्सयोः अन्तः स्वर्गलाभाक्षिप्तः वीररसः निवेशितः। सुराङ्गनाभिराश्लिष्टाः इति कथनेन शृङ्गारस्य ज्ञानं जायते। फेरुनारिभिरावृताः मृतदेहाः इति कथनेन विवत्सस्य अपि उपस्थितिः जायते। परन्तु मध्ये वीररसाक्षिप्ताः भावाः अपि अत्र निवेशिताः सन्ति। अतः शृङ्गारविभत्सयोः मध्ये यः विरोधः तस्य विरोधस्य अपि परिहारः अनेन क्रमेण जायते। यदि कुत्रचित् एकस्य रसस्य विरुद्धौ द्वौ रसौ अथवा एकस्य भावस्य निकटे एकस्य रसस्य मुख्यत्वे विरुद्धयोः द्वयोः रसयोः अंगांगीभावेन स्थितिर्वर्तते तत्रापि विरोधः परिहृतः भवति। तदर्थम् उदाहरति एकं पद्यम् उत्क्षिप्ता कवरीभरं विवलिता पार्श्वद्वयं न्यकृतः पादाम्भोजजुगं रुषा परिहृता दूरेण चेलाञ्चलं गुह्णन्ति त्वरया भवत् प्रतिभट क्षमापाल वाम भ्रुवां यान्तीनां गहनेषु कण्टकचिता केकेन भूमिरुहः। अत्र समासोक्ति अवयवानां तरुकामी कर्तृकरिपुकामिनी कवर्यादिग्रहणरूपाभ्याम् अत्र समासोक्ति अवयवाभ्यां तरुकामी कर्तृकरिपुकामिनी कवर्यादिग्रहणरूपाभ्यां प्रकृत अप्रकृत व्यवहाराभ्यां व्यक्तयोः करुणशृङ्गारयोः राजविषयकृतिभाव भावाङ्गत्वम्। अर्थात् अत्र कथितम् अत्र इदमेव तात्पर्यम् अस्माभिः आकलितुं शक्यते यत् अस्मिन् पद्ये एकत्र भूमिरुहाः नायकभूताः सन्ति, वृक्षाः नायकभूताः सन्ति। ते अरण्ये विद्यमानानां रिपुकामिनीनां कवरीभरं गुह्णन्ति, चेलाञ्चलं गुह्णन्ति, पादमपि स्पृशन्ति। एतेन शृङ्गाररसः आगच्छति। परन्तु रिपुकामिनीनां या अवस्था अत्र वर्णिता वर्तते, शत्रुभयेन ताः पलायिताः सन्ति, अरण्ये लुकायिताः सन्ति, तेन करुणरसोऽपि आगच्छति। शृङ्गारकरुणयोः मध्ये यद्यपि विरोधः वर्तते तथापि एतौ द्वौ विरुद्धौ रसौ राजस्तुतेः अंगत्वेन वर्तेते। अतः अत्र विरोधस्य परिहारः जायते। काव्यस्य आत्मा रसः इति अस्माभिः आलोचितमस्ति। एतादृशस्य रसस्य अपि केचन दोषाः भवन्ति। ते दोषाः कथम् आलोचिताः सन्ति रसगङ्गाधरे पण्डितराजेन जगन्नाथेन। अधुना तद्विषये अस्माभिः किञ्चित् आलोच्यते। तत्र आदौ जगन्नाथः कथयति यत्र विभवादिभिः अभिव्यक्तस्य रसस्य स्थितिर्भवति तत्र यदि रसः स्वशब्देन उच्यते तर्हि तत्रापि दोषः आगच्छति। सः कीदृशः दोषः? सः दोषः वमनाख्यः दोषः भवति। वमनं भवति चेत् तत् न गुणाय कदाचन। तद्वत् यदि रसः वाच्यभूतः भवति, स्वशब्देन उच्यते, तर्हि सः रसः तत्र वाच्यमानः भवति। अपि च वमनाख्यः दोषः यथा अस्माभिः अङ्गीक्रियते तदानीं तत्र रसस्य वाच्यीकरणे वमनाख्यदोषस्य सम्भवोऽपि जायते इति जगन्नाथः तत्र कथयति। अग्रेपि सः कथयिष्यति कापेयकल्पना इति। कपिनां चेष्टा यथा निरर्थकी तथापि रसानां स्वशब्देन यदा रसानाम् उक्तिर्भवति तद्वत् सा उक्तिः निरर्थकी भवति। अतएव कापेय चेष्टावत् कापेयकल्पनावत् रसस्य स्वशब्देन उक्तिः जायते। अत्रापि वमनाख्यदोषस्य उट्टङ्कनं भवति। अतः रसस्य वाच्यीकरणं कदाचित् न करणीयं। कदाचित् रसः सर्वदा व्यङ्ग्य एव।
एवं रूपेण स्थायी संचारिणोः अपि स्वशब्दवाच्यत्वेन दोषः भवति। जे अष्टौ स्थायी भावाः अस्माभिः आलोचिताः रत्यादिक्रमेण रतिः शोकः रतिः शोकश्च हास्यश्च इति रूपेण जे अष्टौ स्थायी भावाः अस्माभिः आलोचिताः सन्ति। 33 जे व्यभिचारी भावाः अपि सन्ति पंडितराजमतेन 34 व्यभिचारी भावाः तेषां यदि स्वशब्देन कथनं भवेत् तत्रापि भवनाख्य दोषस्य प्रादुर्भावो जायते तत् सर्वदा निष्फलाय एव। अतः तेन काव्यस्य माधुर्यं न वर्धते प्रत्युत काव्यस्य महिमहानिर्जायते। रसदोष आलोचना प्रसंगे जगन्नाथः पुनः कथयति विभावानुभावयोः यत्र सम्यक् प्रत्ययः नास्ति अथवा विलम्बेन यत्र प्रत्ययो जायते तत्र रसास्वादे अपि विलम्बः भवति कदाचित् रसस्वादोपि न जायते अतः तत्रापि रसदोषः भवति। पुनः कथयति समबल प्रबल प्रतिकूल रसांगानां निबंधनं तु प्रकृत रस परिपोष प्रातिपिकमिति तत्रापि दोषो जायते। अर्थात यदि प्रकृत रसस्य तुल्यबल युक्तस्य अपरस्य कस्यचित् रसस्य अथवा प्रकृत रस अपेक्षया प्रबलस्य कस्यचित् रसस्य अथवा प्रतिकूल रसांगानां यत्र निबंधनं भवति प्रकृत रस अपेक्षया यत्र विरोधी रसानां अंगानां समबलत्वं जायते अथवा विरुद्ध रसस्य प्रबलत्वं जायते अथवा विरुद्ध रसस्य प्रतिकूल अंगानां स्थितिः यत्र बहुल रूपेण वर्तते तत्रापि रसप्रतीतिः सम्यक् रूपेण न भवति। अत्र कथनस्य अभिप्रायः एते जे रसदोषाः जायन्ते तेषां स्थितिः यथा प्रकृत रस वर्णन समये न स्यात् तथा अस्माभिः ध्येयम्। काव्य रचना काले कविनापि चिन्तनीयम्। अथवा अन्यत्र कदाचित् यदि प्रकृत रसस्य उपस्थापना यदा क्रियते तदानीं एतादृशानां विरुद्धानां वर्णना यथा न स्यात् तथा अस्माभिः चिन्तनीयम्। प्रबंधे प्रकृतस्य रसस्य प्रसंगान्तरेण विच्छिन्नस्य पुनर्दीपने सामाजिकानां न सामग्रेण रसास्वादः इति विच्छिन्न दीपनं दोषः। अत्र अयम् अभिप्रायो जायते नाटके भवतु श्रव्यकाव्ये वा भवतु यदा सहृदयाः कस्यचित् रसस्य अनुभवं कुर्वन्ति तदानीं केनचित् कारणेन यदि तथाविधस्य रसस्य प्रकाशने बाधा जायते अथवा प्रकृत रसस्य विच्छेदः क्रियते अन्यत् किमपि वर्ण्यते तर्हि तत्र विच्छिन्नस्य रसस्य पुनः यदि दीपनं क्रियते तर्हि तत्र विच्छिन्न दीपन दोषः आगच्छति। एवं चेत् प्रकृत रसस्य आस्वादने बाधा जायते भंगो जायते प्रकृतस्य रसस्य। अतः असौ अपि अन्यतमः रसदोषः इति पंडितराजेन दर्शितम्। अन्यंगपि रसदोषं प्रकाशयितुं जगन्नाथः लिखति तथा तत्तत् रसप्रस्तावना अनर्हे अवसरे प्रस्तावः विच्छेद अनर्हे च विच्छेदः इत्यपि दोषद्वयं आपतति। अत्र इदं तात्पर्यं यत्र रसस्य उपस्थापनस्य आवश्यकता नास्ति तस्मिन् समये यदि रसस्य प्रस्तावः क्रियते अथवा यस्मिन् समये रसस्य विच्छेदः कर्तुं न युज्यते तस्मिन् काले यदि रसस्य विच्छेदः क्रियते तर्हि एतद्द्वयमपि दोषत्वेन परिगण्यते। अतः कविना सावधानेन भाव्यं कुत्र रसस्य विच्छेदः कर्तव्यः कुत्र रसस्य विच्छेदः न कर्तव्यः अथवा आवश्यकता नास्ति रसस्य उपस्थापनं न करणीयं। यदि अनवसरे रसस्य उपस्थापना क्रियेत अथवा यत्र रसस्य विच्छेदः न करणीयः तस्मिन् काले यदि रसस्य विच्छेदः अपि क्रियते तर्हि एतत् स्थलद्वयं रसदोषरूपेण गण्यते। एतत् उदाहरण प्रसंगे जगन्नाथः लिखति संध्यावंदन
देव जजनादि धर्म वर्णने प्रसक्ते कयापि कामिन्यः सह कस्यचिति कामुकस्य अनुराग वर्णने प्रथमः दोषः आपतति। अर्थात जत्र रसस्य अवतारणस्य आवश्यकता नास्ति, यदि तत्र रसस्य उपस्थापनं क्रियते तत्र दोषः। यथा संध्या वंदनादि कार्यं प्रचलति, तस्मिन् समये यदि कस्यचिति पूजकस्य अथवा धार्मिकस्य कयाचित् नायिकया सह अनुराग वर्णनं कविना क्रियते तर्हि तत्र रसस्य असमये उपस्थापनत्वात् दोषः जायते। एवंपि समुपस्थितेषु महा आहव दुर्मदेषु प्रतिभटेषु मन्म भिन्दी वचनानि उद्गिरच्छु नायकस्य संध्या वंदनादि वर्णने। पुनः द्वितीय प्रकारः दोषः कथं जायते, यदा महत् युद्धं प्रारभ्यते तदानीं यदि नायकः युद्धस्थलं विहाय वदति अधुना अहं संध्यावंदनादिकं करिष्यामि। संध्यावंदनादिकम् इत्युक्ते दिवसे यदा युद्धं भवति, मध्याह्न संध्या आगच्छति, मध्याह्न समये युद्धं यदा भवति तदानीं युद्धं विहाय यदि नायकः वदेत् नहि नहि अहम् अधुना संध्यावंदनादिकं कार्यं कर्तुं गच्छामि तर्हि अत्र अनवसरे रसस्य विच्छेदो जायते। अतः एतादृशं वर्णनं कविना न करणीयं। यदि एतत् क्रियते तर्हि एतत् द्वयं दोषरूपेण परिचितं भवति। एवं रूपेण अत्र जगन्नाथस्य अभिप्रायः भवति, नायकस्य यावत् ऐश्वर्यम् अस्ति, यावत् बलमस्ति अथवा यावत् साधनानि सन्ति तदपेक्षया प्रतिनायकस्य अधिकरूपेण सम्पदः स्थितिः, साधनानां स्थितिः, बलस्य स्थितिर्वा न उपस्थापनीया। नायकस्य निकटे यत् यत् साधनमस्ति तदपेक्षया प्रतिनायकस्य अधिकतरं किमपि अस्ति इति वर्णयितुं न शक्यते। यदि वर्ण्यते तर्हि तत्रापि दोषः आगच्छति। अत्र कथमिति चेत् एतादृशं वर्णनं क्रियते चेत् तर्हि प्रतिनायकस्य अपेक्षया प्रकृतनायकस्य अपकर्षः जायेत। तेन रसस्य पुष्टिः सम्यक् रूपेण भवितुं नार्हति। अस्मिन् प्रसंगे मम स्वकीयं किञ्चित् मतमस्ति। अहं चिन्तयामि नायकस्य यावन्ति साधनानि सन्ति, यावत् बलमस्ति, यावती सम्पद अस्ति तदपेक्षया यदि अतिरिक्तरूपेण प्रतिनायके किञ्चित् अस्ति इति वर्ण्यते तर्हि अत्र दोषः भवति इति अहं न चिन्तयामि। कथमिति न, मन्मतेन नायकपेक्षया प्रतिनायकस्य अधिकं तावत् बलं भवतु, अधिका तावत् सम्पत् भवतु, अधिकानि तावत् साधनानि बलानि वा भवन्तु, परन्तु अन्ततो गत्वा नायकेन प्रतिनायकस्य विनाशः क्रियते। अतः नायकस्य उत्कर्षः अवश्यं भावी। रामायणेऽपि अस्माभिः एतद् दृश्यते। रामचन्द्रः नायकः, रावणः प्रतिनायकः। रामचन्द्र अपेक्षया रावणस्य विभूतिः अधिका, बलानि अधिकानि। तत्र सर्वतोभावेन राम अपेक्षया रावणस्य समग्रं चरित्रं, साधनं, बलं, सहायकानि च अधिकरूपेण तत्र वर्णितानि आसन्, परन्तु अन्ततो गत्वा नायकस्य रामस्य अपि विजयः जातः। भवतु तावत् ते तु गुरवः भवन्ति जगन्नाथाः, तेषां तु अभिप्रायः इत्थमेव, अस्माकं तु अभिप्रायः इत्थमेव अस्ति। अस्मिन् प्रसंगे जगन्नाथः पूर्वपक्षम् उत्थाप्य पुनः परपक्षं स्थापयति। सः कथयति, न च प्रतिनायक उत्कर्षस्य तदभिभावक नायक उत्कर्षांगत्वात् कथम अवर्णनीयम् इति चेत् तस्य समाधान जगन्नाथः कथयति, यादृशस्य प्रतिनायक उत्कर्ष वर्णनस्य तदभिभावक नायक उत्कर्ष अंगता संपादकत्वं तादृशस्य इष्टत्वात् तत् विरोधिनः एव निषिध्यत्वात् इदं एव जगन्नाथस्य मतं भवति। न च प्रतिपक्षस्य प्रकृतपेक्षया वर्ण्यमानः उत्कर्षः स्वाश्रय हंतृता मात्रादेव प्रकृतगतम् उत्कर्षम् अतिशययते। अतः न दोषावहः इति वाच्यं। जगन्नाथस्य अयम् अभिप्रायः। इतः पूर्वं मया यदुक्तं जे नायकेन प्रतिनायकस्य विनाशः भवति इति, तस्य वैपरीत्यं किमपि मतम् अत्र उपस्थापयति जगन्नाथः। सः कथयति,
एवंगपि कश्चित् बराकः सवरः विशसर प्रयोगेन यदि प्रकृतं नायकं हन्यात् तर्हि तस्य उत्कर्षः किं वा वर्धेत। अतः प्रकृत नायक अपेक्षया प्रतिनायकस्य उत्कर्षः न वर्णनीयः इति जगन्नाथस्य अभिप्रायः। परन्तु अस्माकं मतेन रावणः प्रतिनायकः भवति, रामः नायकः भवति, तत्र बराकः सवरः इव रावणः न भवति। अतः उभयोः आवयोः मतयोः इदमेव पार्थक्यम्। अतः परं अनौचित्य विषये जगन्नाथः आलोचयति। अनौचित्यं तु रसभंग हेतुत्वात् परिहरणीयम्। रसभंगः इत्युक्ते इदं तु नवीनं तत्त्वम्। इतः पूर्वम् अस्माभिः साहित्य विषये अलङ्कार शास्त्राणि यानि यानि अधीतानि तत्र रसभंगः इति शब्दः श्रुतः, परन्तु रसभंगस्य का संज्ञा इति अस्माभिः न श्रुतम्। तत्र जगन्नाथः रसभंगस्य संज्ञां दातुं लिखति। भंगश्च पानकादिरसादौ सिकतादि निपात जनिता इव अरुन्तुदता। पानकादि रसे यथा सिकता प्रभृतीनां समावेशे पानकर्तुः अरुचिर्जायते, तथा रसास्वादन काले यदि किंचित् वैपरीत्यम् आगच्छति तदा रसस्य आस्वादे बाधा अपि जायते। अतः रसभंगः इति उच्यते। अनौचित्य प्रसंगे जगन्नाथः आलोचयति। तच्च जाति देश काल वर्णाश्रम वयोवस्था प्रकृति व्यवहारादेः तस्य तस्य यत् लोक शास्त्र सिद्धम उचित द्रव्य क्रियादिः तद्भेदः इति। अत्र जात्यादेः अनुचितं यथा गवादेः तेजोबलकार्याणि पराक्रमादीनि सिंहादेश्च साधुभावादीनि स्वर्गे जराव्याध्यादि भूलोके सुधासेवनादि शिशिरे जलविहारादीनि ग्रीष्मे बह्निसेवा ब्राह्मणस्य मृगया बाहुजस्य प्रतिग्रहः शूद्रस्य निगमाध्ययनं ब्रह्मचारिणः जतेश्च ताम्बूलचर्वणं दारा उपसंग्रहः बालवृद्धयोः स्त्रीसेवनं यूनश्च विरागः दरिद्राणाम् आढ्यता आढ्यानं च दरिद्राचारः इति यदि व्यवहारः स्यात् तर्हि अनौचित्यं जायेत। परन्तु यदा कविः काव्यं लिखति तदानीम् अधुना अस्माभिः यत् यत् आलोचितं तत्र गवादीनां कृते तेजोबलकार्याणां वर्णनं, तत्र सिंहादीनां साधुभावादीनां वर्णनं, स्वर्गे जराव्याध्यादि प्रादुर्भावः, भूलोके अमृतपानम् इत्यादि रूपेण यदि कविः वर्णनं करोति तर्हि तत्र अनौचित्य दोषः जायते। अतः आनन्दवर्धनेन ध्वन्यालोके लिखितम् अनौचित्यादृतेनान्यत् रसभंगस्य कारणम् औचित्योपनिबन्धस्तु रसस्य उपनिषत् परा। यदि अनुचित्यं भवति तर्हि तत्र रसभंगो जायते। अनौचित्यं विहाय रसभंगस्य अन्यत् किमपि मुख्यं कारणं नास्ति। यदि औचित्यानुसारी वर्णना क्रियते तर्हि तत्र रसस्य पुष्टिः परमा स्यात्। सहृदयानां कृते सः रसः आस्वाद्यः भवेत्। अस्मिन् प्रसंगे जगन्नाथः प्रकृतिगतम् औचित्यं प्रदर्शयति। प्रकृतयः दिव्याः अदिव्याः दिव्यादिव्याश्च धीरोदात्तः धीरोद्धतः धीरललितः धीरशान्तश्च इति अपि भेदेन नायकः चतुर्विधः क्रमशः उत्साहः क्रोधः कामिनीरतिः निर्वेदश्च पुनः एतेषां जायते। पुनः एते अपि उत्तम मध्यम अधमत्वेन अपि विभज्यन्ते। तत्र प्रकृति औचित्यं कथमिति चेत् रत्यादीनां भयातिरिक्तस्थायीभावानां सर्वत्र समत्वे अपि रतेः संभोगरूपायाः मनुष्येषु इव उत्तमदेवतासु स्फुटीकृत सकल अनुभावं वर्णनम् अनुचितम्। दिव्यनायकानां क्रोधः यथा वर्ण्यते अदिव्यनायकानां तथा क्रोधः न वर्णनीयः। यत्र सहृदयानां रसबोधः प्रमाणसिद्धः तत्रैव साधारणीकरणस्य
कल्पना अस्तु, परंतु सर्वत्र साधारणीकरणेन रसस्य बोधः भवतु इति कृत्वा जत्र यथा जेन प्रकारेण यादृच्छिकतया यत्र कुत्रापि रसस्य वर्णना कर्तुं न शक्यते। गीतगोविन्दकारः श्रीमान् जयदेवः अस्ति। गीतगोविन्दे सः राधाकृष्णयोः शृङ्गारलीलां यथा वर्णयति सा शृङ्गारलीला अतिरिक्ता भवति इति पण्डितराजस्य अभिप्रायः। अतएव यथा मदोन्मत्तः हस्ति किमपि न जानाति पुष्पमालादिक सर्वं पददलितं करोति बहुमूल्यं पदार्थं अपि सः पदे नाशयति, तद्वत् जयदेव प्रभृतयः केचन शास्त्रस्य परम्परां पददलितां कृतवन्तः। कथनस्वयं अभिप्रायः जयदेवेन रचिते गीतगोविन्दे यथा शृङ्गारस्य स्फुटता जायते तेन काव्यव्यवहारः ह्रासतं गच्छति, तेन काव्यव्यवहारः ह्रासतं गच्छति। अतः तादृशः रचनाप्रकारः न करणीयः इति जगन्नाथस्य अभिप्रायः। अत्र मया एतत् प्रतिपादयितुं शक्यते यत् जयदेवः एकः भक्तः आसीत्। हरिभक्तेन मग्नः सन् सः यत् किञ्चित् रचितवान् तत् सर्वं सः सम्यक् रूपेण न जानाति, किं करोति किं न करोति इति। कथितमस्ति स्वयं भगवान् आगत्य स्वयं गीतगोविन्दं रचितवान् इति। अतः तस्य रचनायां पण्डितराजेन अयं यः दोषः प्रदर्शितः सः सम्यक् इति अस्माकं न प्रतिभाति। अतः एतादृशम् अनुचित्यमपि कदाचित् कदाचित् रसस्य परिपोषाय भवति। एतादृशी दिक् जगन्नाथेन अस्माकं कृते प्रदर्शिता। तर्हि एतावत् मात्रेण अत्र अस्माकं विरामः अस्तु। अस्मिन् पर्याये अस्माभिः औचित्यम् अनुचित्यं दोषरसदोषपरिहारः इति एवं भूताः केचन विषयाः आलोचिताः। भवन्तः सम्यक् रूपेण एतेषाम् अध्ययनं कुर्वन्तु, मूलपाठस्य अवलोकनमपि कुर्वन्तु। इतः परं पाठ्यान्तरं वयं गच्छामः। तावत् शुभमस्तु।